नमो नमः। इदम् आकाशवाणी दिल्ली संस्कृत सौरभं कार्यक्रमस्य अन्तर्गत श्रूयताम्। अस्माकं समाजः धर्मशास्त्रञ्च वयम् अद्य विषयोपरि चर्चाः कुर्वन्ति। अद्य अस्माकं सह सन्ति श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य धर्मशास्त्र विभागस्य सहायकाचार्यः डॉक्टर सुदेश सिंह शास्त्री वर्यः अत्र वर्तते एवम् अहमस्मि ध्वनिका सूद। नमो नमः महोदयः। भवन्तः धर्मशास्त्रस्य विशेषज्ञाः सन्ति, तर्हि भवतां मते समाज एवं धर्मशास्त्रं किम्? नमो नमः। समाज एवं धर्मशास्त्र। समाजः नाम मनुष्यानां समूहः नाम समाजः। यत्र मनुष्याः वसन्ति यस्मिन् पटले स्थले वा गृहस्थले परिवेशे यत्र जनाः स्वकीयं कार्यं परस्पर साहाय्येन कुर्वन्ति तत्र जनाः एकस्य उपरि परस्पर आचार व्यवहारेण यत्र निवसन्ति कार्यं कुर्वन्ति तत्र समाज निहितं वर्तते। समाजे जनाः एकः अपरस्य उपरि अपरः एकस्य उपरि निर्भरः भवति। निर्भरतायाः तात्पर्यं भवति केवलं मानव जीवने न तु केवलं भोजनार्थमेव न तु केवलं भ्रमणार्थमेव मानव जीवने समाजस्य आवश्यकता भवति परस्पर सहयोगस्य भावनायाः। यदा परस्पर सहयोगस्य भावना भविष्यति तदा समाजे परस्पर संयम भविष्यति, तर्हि जनाः सौलभ्येन जीवनं यापनं कर्तुं शक्यन्ते। इदानीं विषयः वर्तते समाजे धर्मशास्त्रं। चिन्तनं भवति धर्मशास्त्रं किम्, अतः समाजं किम्? अत्र पूर्वं मया उक्तं मनुष्याणां समूहः समाजः। यत्र मानवाः निवसन्ति स समाजः। अस्मिन् समाजे धर्मं कथं निर्वाहतुं शक्यन्ते वयम्? अत्र धर्मशब्दविषये मनुष्याणां विना धर्मस्य परिपालनं न भवितुं शक्यते। अत्र धर्मशब्द धर्मशास्त्रदृष्ट्या धर्मशब्द ध्रीधातु मन प्रत्यये ध्री धारण पोषण इत्यस्मात् धातोः धर्मशब्दोऽयं निष्पद्यते। धारणात् धर्म इत्याहुः धर्मं धारयति प्रजाः। अत्र धर्मं धारयति प्रजाः। अत्र प्रजा कुत्र निवसति? राष्ट्रे, लोके, समाजे, परिवारे, गृहे च जनाः निवसन्ति। ये जनाः समाजे निवसित्य तत्र धर्मम् आचरन्ति, धर्मं पालयन्ति। अतः समाजं विना धर्मस्य कोऽपि उपादेयता न वर्तते। अर्थात् शृङ्गविहीन विषये साहित्य विषये अपि उक्तं पशुपुच्छ विषाणहीनः। अर्थात् मनुष्यः साहित्य संगीत कलाविहीनः साक्षात् पशुपुच्छ विषाणहीनः। यस्य पार्श्वे स्वस्य धर्मः आचरणम् अवधारणा वृत्ति नास्ति तर्हि तस्य जीवन समाजे निरर्थकः भवति इति। अस्तु, अनन्तरे वयं जानीमः यत् विभिन्न आचार्यैः स्वस्वमतानि शास्त्रेषु धर्मस्य विषये प्रतिपादितानि। तर्हि अत्र प्रश्नः अस्ति यत् धर्मसमाजस्य उपयोगिता अस्माकं शास्त्रेषु किं वर्तते? सर्वादौ धर्मशब्दे धर्मशास्त्रे उक्तं श्रुतिस्तु वेदविज्ञेयो धर्मशास्त्रं तु वैस्मृतिः। श्रुतिशब्दः अत्र वेदशब्देन परिभाष्यते। श्रुतिः नाम वेदः। श्रुतिशब्दः श्रवणगोचरमात्रेण भवति, श्रवणसंस्कारः। स्मृति श्रवण अनन्तरं स्मृतिपटले यत् किञ्चित् अस्ति तत् स्मृतिशास्त्रे विहितम्। अत्र धर्मशास्त्रं नाम स्मृतिशास्त्रम्। अत्र धर्मशास्त्रविषये अनेकेषु शास्त्रेषु अपि उद्ध्रियन्ते। यथा जैमिनी न्यायमाला विस्तरे अपि धर्मशास्त्रस्य अस्ति। मीमांसा परिभाषायां धर्मशास्त्रविषये चोदनलक्षणार्थो धर्मः अपि उक्तम्। मनुस्मृति धारणात् धर्म इत्याहुः धर्मशास्त्रे अपि उक्तम्। अतः भगवद्गीतासु अनेकेषु शास्त्रेषु धर्मशास्त्रस्य विषये धर्मस्य परिभाषा नानाविधदृष्ट्या दृष्टं कथितञ्च। अनन्तरम् इदानीं भवन्तः वयं धर्मः कः वर्तते, तस्य स्वरूपं किम् अस्ति, तस्य प्रकाराः कः सन्ति, अस्मिन् विषयोपरि किञ्चित् प्रकाशं ददातु। धारण संयुक्तो सः धर्मः। धर्म केवलम् ऑप्टिकल रूपेण नास्ति। यथा आचरन्ति जनाः स्वकीये जीवने उज्ज्वल भविष्य कामना पूर्तये च स्वकीयम् आचरणं धर्मानुकूलम् आचरन्ति। धर्मः न केवलं शब्दरूढ विशेषः। धर्म अत्र धारण शब्द संयुक्तः वर्तते। अत्र आचरण रूपेण यदि वयं पश्यामः यथा धर्मशास्त्रे लक्षण विषये तु 10 विध धर्मलक्षणम् अत्र लिखितं सन्ति।
यथा धृति क्षमा दमः स्तेयं शौचम इंद्रिय निग्रहः धीर्विद्या सत्यम क्रोधो दशकम धर्म लक्षणम। दशकम धर्म लक्षणम एते मनुष्ये प्रत्येक मनुष्यस्य हिते सर्वे धर्मा आचरन्ति। एते लक्षणानि न केवलं समाजे प्रत्येकस्मिन् मनुष्येषु एतानि लक्षणानि दृश्यन्ते। यथा धृति अर्थात् धैर्यं, धृतिः क्षमा क्षमाशीलः, दमः अहंकारस्य दमनम्, अस्तेयं न स्तेयः न चौर्यं, शौचं शुचितायाः भावः। इदानीं स्वच्छता अभियान विषये चलति। इदानीं शौच शब्दस्य अर्थः सामाजिक रूपेण यदि वयं पश्यामः चेत् शुचिः पवित्रता, पवित्रता बाह्य पवित्रता आभ्यन्तर पवित्रताश्चेति। अत्र तत्र उक्तमस्ति पवित्रीकरणे अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् स पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। स्नानात् इत्यादि क्रिया शारीरिक शुद्ध्यर्थं भवति, परन्तु वाचिक शुद्धि कायिक शुद्धि कथं भवति? अत्र स्वच्छ सामाजिक दृष्ट्या धर्म स्वच्छता दृष्टि किं विद्यते? समाजे स्वच्छता कथं भविष्यति? यदि मनुष्यः स्वकीयं शरीरं स्वच्छ कृत्वा स्नानादिकं कृत्वा स्वच्छ भवति, यदा एक स्वस्थ शरीरे स्वस्थ मस्तिष्कः निवासं करोति। अवधारणानुसारं समाजे स्वच्छताया विषये इदानीं स्वच्छता अभियान सर्वकारेण चलितं। तत्र स्वच्छता अभियान विषये किं? शास्त्रे स्वच्छतायाः तात्पर्यं विद्यते न केवलम् अत्र भौतिकी स्वच्छता अपितु वैचारिकी स्वच्छता अपि विद्यते। वैचारिकी स्वच्छता कथं स्यात्? धर्मे ये दशकं धर्मलक्षणेषु आचरणात्, सत्कर्मात्, सच्चिन्तनानन्तरं मनुष्यः यत् सत्कार्यं करोति तत् चिन्तनं कृत्वा आचरति। यत्र कुत्रापि तिष्ठति, छात्रः यदा स्वकीयं कक्षायां तिष्ठति, अध्यापकः पाठयति, कार्यकर्तारः कुत्रापि कार्यं कुर्वति, तत्र यत्र कुत्रापि तस्य मनसि चिन्तनं भवति स्वच्छतायाः, तर्हि तस्य स्वच्छतायाः कार्ये अपि तस्य कार्यशैलीरूपेण स्वच्छता प्रतिभाति। एवं च तस्य औरा माध्यमेन प्रभावरूपेण अनेकाः जनाः अपि स्वच्छतां स्वीकुर्वन्ति, तदा परिवेशः अपि स्वच्छताम् आयाति। इति रूपेण इत्यनुसारेण समाजे स्वच्छतायाः प्रभावः भविष्यति इति। अस्माकं धर्मशास्त्रे विभिन्नाः विषयाः प्राप्यन्ते, तर्हि विषयेषु उपरि किञ्चित् भवतां मतमपि अस्ति, तर्हि वदेत्। मुख्यरूपेण धर्मशास्त्रे मुख्य प्रतिपादितानि विषयानि सन्ति आचारः, व्यवहारः, प्रायश्चित्तः। इदानीं मया पूर्वोक्तम् आचारः यदा मनुष्यस्य जन्मः भवति, इदानीं विषयः भवति समाज एवं धर्मशास्त्र। धर्मस्य परिपालनं समाजे सामाजिक जनानां द्वारा भवति। अत्र चिन्तनं किं भवति कि यदा धर्मशास्त्रे संपूर्ण मानव जीवन चतुर्षु आश्रमेषु विभक्तो वर्तते, यथा ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यास आश्रमश्चेति। अत्र आश्रम व्यवस्था उपरि यदि वयं पश्यामः, धर्मशास्त्रं नास्ति केवलं धर्मस्य शास्त्रं। धर्मशास्त्रस्य नाम मानवशास्त्रं, मानवकल्याणकरं शास्त्रं धर्मशास्त्रं, मानवोपकारक शास्त्रं धर्मशास्त्रम्। अत्र मानव जीवनं यदा मनुष्यस्य जन्मः भवति, तत्र वेदेषु अपि उक्तं जीवेत शरदः शतं, पश्येम शरदः शतं, प्रब्रवाम शरदः शतम् इति भावनया आश्रम व्यवस्था यदि भवति, मानवस्य जन्म भवति, जन्मनान्तरं तस्य संस्काराः भवन्ति। संस्कारानन्तरं यदा सः विद्यालयं प्रति गुरुकुलं प्रति गच्छति वेदाध्ययनाय या पठनाय, उपनयन संस्कारं तदा तस्य उपनयन संस्कारः भवति। उपनयन संस्कारानन्तरं सः विद्यालयं प्रति गच्छति, वेदशाखायां पठति, गुरुसमीपे गत्वा तत्र तिष्ठति। सः बालकः कुतः समागतः? समाजतः, परिवारतः, गृहतः गतः बालकः। तत्र सः समाजे सेवा कर्तुं सुष्ठुतया पठनार्थं सर्वांगीण विकासाय शिक्षार्थं गुरुकुले अथवा विद्यालये वा गच्छति। सम्मार्जनं कृत्वा तस्य परिशोधनं ज्ञानद्वारा, आचारद्वारा, संस्कारद्वारा भवति, तदा सहैव मनुष्यतां, मानवतां प्राप्नोति। मया पूर्वमपि पठितं, मनुष्यस्य जन्मः तु सहज भवति, सरलतया भवति, परं मनुष्यता तस्य दौर्लभ्येन, अतिदौर्लभ्यतेन प्राप्नोति। अत्र मनुष्यतायाः तात्पर्यं किं? मनुष्यस्य कृते ये निहिताः भावाः, जनानां कृते ये निहिताः आचाराः, ये आचाराः धर्मशास्त्रस्य याज्ञवल्क्यस्मृतौ आचार अध्याये निरूपिताः। यथा कदा उपनयन संस्कार भविष्यति,
कदा तस्य संस्काराः भविष्यन्ति, संस्कारानन्तरं गुरुकुले गमिष्यति, तदनन्तरं समावर्तनं संस्कारानन्तरं पुनः गृहस्थ आश्रमं प्रति समागमिष्यति। मनुस्मृतौ अपि उक्तं द्वितीयम् आयुषो भागं कृतदारो गृहे वसेत्। आयुष्य द्वितीय भागे अर्थात समावर्तन संस्कारानन्तरं स गृहस्थ आश्रमं प्रति आविशति। तस्मिन् विषये अपि मनुना उक्तं यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथैव गृहस्थम् आश्रित्य वर्तन्ते सर्वाश्रमाः। चतुर्षु आश्रमेषु श्रेष्ठतमः आश्रमः वर्तते गृहस्थ आश्रमः। अर्थात गृहस्थं विहाय कस्मिन्नपि आश्रमे गन्तुं न क्षमाः न शक्यन्ते। अद्य वयं पश्यामः यत् तत्र पर्यावरणे बहु दूषितः अस्ति, तर्हि धर्मशास्त्रे के उपदेशाः प्रदत्ताः? चतुर्षु आश्रमेषु मानव जीवन विभक्ता वर्तते। तत्र आश्रम व्यवस्था ह्यूमन लाइफ मैनेजमेंट अस्ति। तत्र किं भवति, एकः आश्रमेषु अन्तिम आश्रमः भवति वानप्रस्थाश्रमः, संन्यासाश्रमः। तस्य प्राक् भवति वानप्रस्थाश्रमः। गृहस्थ आश्रमे जनाः स्वकीयं गृहस्थभारम् अधिवहनं कुर्वन्ति। परिवार पालनं, दाम्पत्य जीवनं, मातृपितृसेवा, बालकानां शिक्षा इत्यादि कार्याः भवन्ति। तदनन्तरं धर्मशास्त्र व्यवस्थापकं शास्त्रं वर्तते। तत् व्यवस्थायाः सुव्यवस्थापनार्थम् आश्रम व्यवस्थायां तृतीय आश्रमः वर्तते वानप्रस्थाश्रमः। अत्र वानप्रस्थ शब्देन तात्पर्यमस्ति वनं प्रति प्रस्थानम्। अत्र वनं प्रति प्रस्थानं शब्देन तात्पर्यं किं, समाजे गृहस्थे वा तस्य बन्धुबान्धवाः कुशलाः सन्ति, तस्य आयुः क्षीणः जाता, केशः श्वेतः जातः, अनेक शारीरिक सौन्दर्यतां न्यूनतां जाति, तदा तस्य दायित्वं भवति समाजसेवा। अत्र समाजसेवा कारण पूर्वकं पर्यावरणस्य संरक्षणं कदा भविष्यति, वानप्रस्थं नाम वनं प्रति प्रस्थानं, वनं नाम वनस्पति औषधि आदीनां संरक्षणं। वानप्रस्थी यदा तो यति धर्म अस्ति, धर्मशास्त्रे वानप्रस्थम् अस्ति। वानप्रस्थे किं भविष्यति, तस्यापि नियमाः सन्ति। वानप्रस्थे जनाः कथं जीवनं यापनं कर्तुं शक्यन्ते, तत्र पर्यावरण विषये किं भविष्यति, वनस्पति औषधीनां संरक्षणं करिष्यति। वनप्रस्थे यथा इदानीं हरित क्रांति चेत् पूर्वे भारतदेशे आसीत्, इदानीं पर्यावरण संरक्षणाय वानप्रस्थ आश्रमे तत्र गत्वा पर्यावरण संरक्षण तस्य कार्यं भविष्यति। यथा भवान् अभिज्ञानशाकुन्तले अपि द्रष्टुं शक्यन्ते, यत्र कालिदासस्य आश्रमः अस्ति, तत्र सम्पूर्ण जीवनं किम् अस्ति, जीवन औषधीय जीवन अस्ति। तत्र सम्पूर्ण जीवनं पारिवेशिक जीवनम् अस्ति। तत्र तेषां सर्वेषां जीवनं किं, जीवने वने एव आसीत्। अतः वानप्रस्थे गत्वा पर्यावरण संरक्षणं कर्तुं शक्यते। अत्र पर्यावरण शब्देन तात्पर्यं न केवलं औषधि आदिकं, मनुष्यस्य परितः उभयतः अभितः परितः यत्किमपि विद्यते, मम पार्श्वे यत्किमपि विद्यते, अहं कुत्र निवसामि, अहं कुत्र तिष्ठामि, अहं कुत्र किं करोमि, कुत्र गच्छामि, यत्र कुत्रापि परिवेशः वर्तते स एव पर्यावरणं वर्तते। पर्यावरणस्य निर्माणे धर्मशास्त्रदृष्ट्या मनुष्यः स्वकीयं जीवने चिन्तनं कृत्वा पर्यावरणस्य संरक्षणं कर्तुं शक्यते। वैचारिक पर्यावरणं, भौतिक पर्यावरणं, अन्ते च सर्वं पर्यावरणरूपेण कर्तुं शक्यन्ते। महोदयः, भवतां मते धर्म एवं समाजस्य सामञ्जस्य किम्? धर्मं विना समाजस्य कोऽपि नास्ति निष्कृतिः। धर्मेण हीना पशुभिः समाना। समाजे धर्मस्य उपयोगिता वर्तते अत्र धारण शब्द संयुक्तः। धर्मं विना मनुष्यः, अत्र धर्म नाम नियमः वृतः। जनाः यदि कोऽपि गृहस्थी गृहे निवसति, तस्य धर्मः भवति पारिवारिकी जनानां सेवा। यदि कोऽपि जनः शासकीय सेवायां कार्यं कुर्वन् अस्ति, तस्य धर्मः अस्ति शासकीय सेवा। तदनन्तरं सेवाया माध्यमेन सः धर्मं पालितुं शक्यते। धर्मम् आचरणरूपेण कृत्वा स समाजस्य सेवा कर्तुं शक्यन्ते। अतः अहं वक्तुं शक्नोमि, धर्मं विना समाजस्य कापि गतिः नास्ति। इदानीं वयं संस्कृत सौरभं कार्यक्रमे श्रुतम्। इदानीम् अस्मिन् विषये अस्माकं समाज एवं धर्मशास्त्रञ्च अस्माकं सह वार्ताकाराः आसन् डॉक्टर सुदेश सिंह शास्त्री वर्याः, तेषां सह विदुषी ध्वनिका सूद। इदानीं कार्यक्रमः सम्पूर्णतां याति।